इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादोपाध्यायः। आदौ मुख्यवार्ताः। भारतस्य प्रगत्याः आधारशिलारूपेण विगतैकादशवर्षेषु सर्वकारः महिलानां नेतृत्वं पुनः परिभाषितवान् इति प्रधानमन्त्रिणा नरेन्द्रमोदिना उक्तम्। सिक्किमप्रशासनं भूस्खलनेन पीडितात् चटेन इत्यतः विशेष उदग्रोड्डयनमाध्यमेन मार्गेऽवरुद्धान् स्थानीयान् चालकान् च रक्षति। विदेशमन्त्री डॉ एस जयशंकरः फ्रांस यूरोपीय आयोगस्य च समकक्षैः सह द्वैपाक्षिकं संवादं करिष्यति। अमेरिकादेशे अनधिकृतप्रवासीनामुपरि कृताक्रमणानन्तरं राष्ट्रपतिना डोनाल्ड ट्रम्प इत्यनेन लॉस एंजलस नगरे नेशनल गार्ड इत्यस्य सैनिकानां नियोजनस्य आदेशो दत्तः। अपि च अस्य वर्षस्य फ्रेंच ओपन टेनिस इति क्रीडायाम् इटालियन युगलः सारा इर्रानी जास्मिन पावोलिनी च महिलानां डबल्स इति उपाधिं प्राप्तवत्यौ। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्रमोदी अद्य अवदत् यत् सर्वकारः गतैकादशवर्षेषु प्रभावपूर्ण उपक्रमाणां श्रृङ्खलायाः माध्यमेन महिलानां नेतृत्वस्य विकासं पुनः परिभाषितवान्। केन्द्रस्य एनडीए सर्वकारस्य कार्यकालस्य एकादशपूर्तावधौ श्रीमोदी विकसितभारतस्य यात्रायां महिलानां परिवर्तनशीलां भूमिकाम् आरेखितवान्। सामाजिकप्रसारमाध्यमे प्रधानमन्त्री पुनः दृढीकृतवान् यत् सर्वेषु क्षेत्रेषु यथा विज्ञान, शिक्षा, क्रीडा, नवोद्योग, सशस्त्रसेनादिषु च अनेकाः महिलाः उत्कृष्टतां प्रकटयन्त्यः सन्तीति। सिक्किमप्रशासनेन अद्य भूस्खलनग्रस्त मंगन मण्डलस्य चाटेन इति नगरात् विशेष उदग्रविमानसेवया आहत्य 28 जनानां समुद्धारो विहितः। सर्वे निष्कासिताः पाक्योंग ग्रीनफील्ड विमानस्थानकं यावत् सुरक्षिततया प्रापिताश्च। कार्यमिदं सामान्य मार्ग संपर्क क्षेत्रे प्रवेशावरोधानन्तरं अद्यतन प्रतिकूल परिस्थिति दृष्ट्या क्रियमाणानां समन्वितानां साहाय्योद्धार प्रयासानां च भागः आसीत्। विदेशमन्त्री डॉ एस जयशंकरः अद्यारभ्य फ्रांस यूरोपीय संघस्य बेल्जियम देशस्य च 7 दिवसीयायाम् आधिकारिकयात्रायाम् अस्ति। फ्रांस देशस्य प्रवासकाले विदेशकार्यमन्त्रिणः फ्रांस देशस्य यूरोप अथ विदेशकार्यमन्त्रिणा जीन नोएल बैरोट इत्यनेन सह द्वैपाक्षिक चर्चा भविष्यति। सः फ्रांस देशस्य वरिष्ठ नेतृत्वेन सह अपि सम्मिलितो भविष्यति। अपि च चिन्तकैः प्रसारमाध्यमैश्च सह संवादमपि करिष्यति। डॉ जयशंकरः आदौ भूमध्यसागरीय रैसीना संवादेपि भागं ग्रहीष्यति। अत्रान्तरे यूरोपीय संघस्य यात्रायां डॉ जयशंकरः यूरोपीय संघेन सह व्यूहात्मकं संवादम् आचरिष्यति। डॉ जयशंकरः यूरोपीय आयोगस्य यूरोपीय संसदस्य च वरिष्ठ नेतृत्वेन सह अपि संवादं स्थापयिष्यति। बेल्जियम देशस्य भ्रमणकाले मन्त्री बेल्जियम देशस्य उपप्रधानमन्त्रिणा विदेशमन्त्रिणा च मैक्सिम प्रीवोट इत्यनेन सह द्वैपाक्षिक परामर्शं करिष्यति। बेल्जियम देशस्य वरिष्ठ नेतृत्वेन सह अपि सः मिलिष्यति। सः भारतीय समुदायस्य सदस्यैः सह अपि संवादं करिष्यति। विदेशमन्त्रालयः एकस्मिन् वक्तव्ये अवदत् यत् इयं यात्रा यूरोपीय संघेन फ्रांस बेल्जियम देशैः सह भारतस्य मैत्रीसम्बन्धान् इतोपि प्रगाढतरं करिष्यतीति अपेक्षते। येन विविधक्षेत्रेषु वर्तमानसहयोगाय नवीनीकरणाय च गतिः प्राप्स्यते। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। विगत एकादशवर्षेषु सेवा सुशासन निर्धन कल्याणादीनां मार्गदर्शक सिद्धान्तैः निर्मितं गहन परिवर्तनं भारते दृश्यमानमस्ति। अस्मिन् विशिष्टावसरे आकाशवाणी वार्ताप्रभागः महत्वपूर्णक्षेत्रेषु सर्वकारस्य
प्रभावपूर्णोपक्रमान् उपलब्धीञ्च सामीप्येन अवलोकयति। अद्य वयं मध्यमवर्गस्य सशक्तीकरणार्थं वित्तीयपरिष्काराणां च विषये प्रशासनकृतपरिश्रमं पश्यामः। गतदशकाधिककालात् भारतस्य मध्यमवर्गः राष्ट्रस्य विकासयात्रायाः केन्द्रस्थाने स्थितः अस्ति। करपरिष्कारः भवतु उतो वा तत्सम्बन्धीनां समाह्वानानाम् उपशमनं, सामाजिकसुरक्षाक्षेत्रे उत कौशलविकासे वा भवेत्, मध्यमवर्गस्य सशक्तीकरणार्थं सर्वकारस्य प्रयत्नानां समुल्लेखः महत्त्वपूर्णमस्ति। अमेरिकादेशस्य राष्ट्रपतिना डोनाल्ड ट्रम्प इत्यनेन लॉस एंजलिस नगरे 200 नेशनल गार्ड सैनिकान् नियोजयितुम् आदेशो दत्तः, येन अनधिकृतप्रवासीनामुपरि कृताक्रमणत्वेन सञ्जातायाः अशान्तेः नियन्त्रणे साहाय्यं भवेदिति मन्यते। अस्मिन् नगरे गतरात्रौ अशान्तिः दृष्टा, यत्र प्रधानतया लैटिनो मण्डलस्य निवासिनः इमिग्रेशन एंड कस्टम्स इन्फोर्समेंट इत्यस्य संघीय अभिकर्तृभिः सह संघर्षं कृतवन्तः। केन्द्रीय कृषिमंत्री शिवराज सिंह चौहानः अवदत् यत् कृषिक्षेत्रस्य विकासाय सुलभतया कृषियोग्यफलानां सस्यानां च कृते विविधीकरणम् आवश्यकमिति। विकसितकृषिसङ्कल्प अभियानस्य भागत्वेन बेंगलुरु नगरस्य भ्रमणकाले सम्बोधयन् श्री चौहानः ड्रैगन इति फलस्य कृष्याः लाभान् अधोरेखितवान्। प्रधानमंत्री जी ने कहा विकसित भारत के लिए विकसित कृषि और समृद्ध किसान चाहिए, और विकसित खेती के अंतर्गत ही हमको कृषि का विविधीकरण करके ऐसी कमलम जैसी फसलों की तरफ आना पड़ेगा। उगाना भी आसान है, हम किसानों को एजुकेट भी करेंगे। इससे 3 फायदे हैं। एक, ऑर्गेनिक उत्पाद मिलेगा। दूसरे, इतने न्यूट्रिएंट है इसमें जो मनुष्य के स्वास्थ्य को बहुत बेहतर रखेंगे। तीसरे, इसमें आप 6-7 लाख रुपया भी हर साल कमा सकते हैं। आकाशवाणी अद्य 90तमं स्थापनोत्सवं परिपालयति। 33-शततमवर्षस्य अस्मिन्नेव दिने ISBS इत्युक्ते भारतीय राज्य प्रसारणसेवायाः नाम ऑल इंडिया रेडियो इत्यभिधिया परिवर्तितम्। अयं महत्वपूर्णः अवसरः देशस्य सांस्कृतिक सूचना प्रसारण इतिहासस्य महत्वपूर्णं क्षणम् अस्ति। अस्मिन्नेव दिने एकस्य तादृशस्य स्वरस्य जन्म अजायत् यद्धि सुदीर्घकालं यावत् प्रतिध्वनितुं शक्नोति। तामेव सेवां वयं सम्प्रति आकाशवाणीति नाम्ना प्रतिजानीमः। भारतीय निर्वाचनायोगः कांग्रेस नेत्रे राहुल गान्धिने तस्य आरोपानुद्दिश्य प्रत्युत्तरं दत्तवान्। निर्वाचनायोगेन यत् आयोगस्य निर्देशानुसारं केषामपि मतदानकेन्द्राणां CCTV दृश्यानि सर्वदा निर्वाचनयाचिकानन्तरं सक्षमोच्चन्यायालयेन परीक्षितुं शक्यन्ते इति साम्प्रतं यावत् श्रीमता गान्धिना सविधम् आवेदनं कृतं नास्तीत्यपि निर्वाचनायोगेन उक्तम्। अन्ते क्रीडावार्तासु 25,200तमवर्षस्य फ्रेंच ओपन टेनिस इत्यस्यां क्रीडायाम् इटालियन युगलं सारा ईरानी जैस्मिन पावलिनी चेत्येते क्रीडिके महिला युगलवर्गस्य क्रीडां विजितवत्यौ। पुरुष एकलस्पर्धायां च विश्वस्य प्रथमाङ्कधायिना जैनिक सिनर इत्यनेन सह गतविजेता कार्लोस अल्काराजः साम्मुख्यं करिष्यति। अन्ते मुख्यवार्ताः पुनरेकवारम्। भारतस्य प्रगत्याः आधारशिलारूपेण विगत 11 वर्षेषु सर्वकारः महिलानां नेतृत्वं पुनः परिभाषितवान् इति प्रधानमन्त्रिणा उक्तम्। सिक्किम प्रशासनं भूस्खलनेन पीडितात् चटेन इत्यतः विशेष उदग्र उड्डयनेन मार्गे अवरुद्धान् जनान् रक्षति। विदेशमन्त्री डॉक्टर एस जयशंकरः फ्रांस यूरोपीय आयोगस्य च समकक्षैः सह द्वैपाक्षिकं संवादं करिष्यति। अमेरिका देशे अनधिकृत प्रवासीनामुपरि कृताक्रमणानन्तरं राष्ट्रपतिना डोनाल्ड ट्रम्प इत्यनेन लॉस एंजलस नगरे नेशनल गार्ड इत्यस्य सैनिकानां नियोजनस्य आदेशो दत्तः। अपि च अस्य वर्षस्य फ्रेंच ओपन टेनिस इति क्रीडायाम् इटालियन युगलः सारा इर्रानी जास्मिन पावोलिनी च महिलानां डबल्स इति उपाधिं प्राप्तवत्यौ इति वार्ताः।